हरिः ओम्। नमामि दूतम् रामस्य सुखदम् च सुरद्रमम् पीनदत्तमहाबाहुम् सर्वशत्रुनिवारणम् नानारत्नसमायुक्तकुण्डलादिविराजितम् सर्वदाभीष्टदातारम् सताम् वैदृढमावहे वासिनम् चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानम् नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैः स्वशक्तितः भजामि श्रीहनूमन्तम् हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितम् च विधानतः त्रिवारम् यः पठे नित्यम् स्तोत्रम् भक्त्या द्विजोत्तमः वाञ्छितम् लभतेऽभीष्टम् षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रम् यशोर्थी लभते यशः विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् सर्वकामास्तु सन्देहो हरिः साक्षी जगत्पतिः यः करोत्यत्र सन्देहम् स याति नरकम् ध्रुवम् इति श्रीव्यासराजविरचितम् यन्त्रोद्धारक हनुमत्स्तोत्रम् सम्पूर्णम्।